ॐ अथ श्री आञ्जनेय पञ्चरत्नस्तोत्रम्। रामायण सदानन्दं लङ्कादहनमीश्वरम् यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। अञ्जनाय सूनुमव्यक्तं रामदूतं सुरप्रियं यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। शिवात्मानं कपिश्रेष्ठं ब्रह्मविद्या विशारदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। लोकबन्धुं कृपासिन्धुं सर्वजन्तु प्ररक्षकं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। वीरपूजं महाबाहुं कमलाक्षं च धैर्यदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। हनुमन्त पंचकस्तोत्रं विधिवद्ध्या सदा पठेत् लभते वाञ्छितं सर्वं विद्यां स्थैर्यं जनो ध्रुवम्। रामायण सदानन्दं लङ्कादहनमीश्वरम् यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। अञ्जनाय सूनुमव्यक्तं रामदूतं सुरप्रियं यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। शिवात्मानं कपिश्रेष्ठं ब्रह्मविद्या विशारदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। लोकबन्धुं कृपासिन्धुं सर्वजन्तु प्ररक्षकं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। वीरपूजं महाबाहुं कमलाक्षं च धैर्यदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। हनुमन्त पंचकस्तोत्रं विधिवद्ध्या सदा पठेत् लभते वाञ्छितं सर्वं विद्यां स्थैर्यं जनो ध्रुवम्। रामायण सदानन्दं लङ्कादहनमीश्वरम् यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। अञ्जनाय सूनुमव्यक्तं रामदूतं सुरप्रियं यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। शिवात्मानं कपिश्रेष्ठं ब्रह्मविद्या विशारदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। लोकबन्धुं कृपासिन्धुं सर्वजन्तु प्ररक्षकं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। वीरपूजं महाबाहुं कमलाक्षं च धैर्यदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। हनुमन्त पंचकस्तोत्रं विधिवद्ध्या सदा पठेत् लभते वाञ्छितं सर्वं विद्यां स्थैर्यं जनो ध्रुवम्। रामायण सदानन्दं लङ्कादहनमीश्वरम् यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। अञ्जनाय सूनुमव्यक्तं रामदूतं सुरप्रियं यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। शिवात्मानं कपिश्रेष्ठं ब्रह्मविद्या विशारदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। लोकबन्धुं कृपासिन्धुं सर्वजन्तु प्ररक्षकं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। वीरपूजं महाबाहुं कमलाक्षं च धैर्यदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। हनुमन्त पंचकस्तोत्रं विधिवद्ध्या सदा पठेत् लभते वाञ्छितं सर्वं विद्यां स्थैर्यं जनो ध्रुवम्। रामायण सदानन्दं लङ्कादहनमीश्वरम् यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। अञ्जनाय सूनुमव्यक्तं रामदूतं सुरप्रियं यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। शिवात्मानं कपिश्रेष्ठं ब्रह्मविद्या विशारदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। लोकबन्धुं कृपासिन्धुं सर्वजन्तु प्ररक्षकं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। वीरपूजं महाबाहुं कमलाक्षं च धैर्यदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम्। हनुमन्त पंचकस्तोत्रं विधिवद्ध्या सदा पठेत्
लभते वाञ्छितं सर्वं विद्यां स्थैर्यं जनो ध्रुवम् रामायण सदानन्दं लङ्कादहनमीश्वरम् यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् अंजनाय सूनुमव्यक्तं रामदूतं सुरप्रियं यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् शिवात्मानं कपिश्रेष्ठं ब्रह्मविद्याविशारदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् लोकबन्धुं कृपासिन्धुं सर्वजन्तु प्ररक्षकं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् वीरपूजं महाबाहुं कमलाक्षं च धैर्यदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् हनुमन्त पंचकस्तोत्रं विधिवद्ध्या सदा पठेत् लभते वाञ्छितं सर्वं विद्यां स्थैर्यं जनो ध्रुवम् रामायण सदानन्दं लङ्कादहनमीश्वरम् यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् अंजनाय सूनुमव्यक्तं रामदूतं सुरप्रियं यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् शिवात्मानं कपिश्रेष्ठं ब्रह्मविद्याविशारदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् लोकबन्धुं कृपासिन्धुं सर्वजन्तु प्ररक्षकं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् वीरपूजं महाबाहुं कमलाक्षं च धैर्यदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् हनुमन्त पंचकस्तोत्रं विधिवद्ध्या सदा पठेत् लभते वाञ्छितं सर्वं विद्यां स्थैर्यं जनो ध्रुवम् रामायण सदानन्दं लङ्कादहनमीश्वरम् यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् अंजनाय सूनुमव्यक्तं रामदूतं सुरप्रियं यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् शिवात्मानं कपिश्रेष्ठं ब्रह्मविद्याविशारदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् लोकबन्धुं कृपासिन्धुं सर्वजन्तु प्ररक्षकं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् वीरपूजं महाबाहुं कमलाक्षं च धैर्यदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् हनुमन्त पंचकस्तोत्रं विधिवद्ध्या सदा पठेत् लभते वाञ्छितं सर्वं विद्यां स्थैर्यं जनो ध्रुवम् रामायण सदानन्दं लङ्कादहनमीश्वरम् यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् अंजनाय सूनुमव्यक्तं रामदूतं सुरप्रियं यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् शिवात्मानं कपिश्रेष्ठं ब्रह्मविद्याविशारदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् लोकबन्धुं कृपासिन्धुं सर्वजन्तु प्ररक्षकं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् वीरपूजं महाबाहुं कमलाक्षं च धैर्यदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् हनुमन्त पंचकस्तोत्रं विधिवद्ध्या सदा पठेत् लभते वाञ्छितं सर्वं विद्यां स्थैर्यं जनो ध्रुवम् रामायण सदानन्दं लङ्कादहनमीश्वरम् यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् अंजनाय सूनुमव्यक्तं रामदूतं सुरप्रियं यदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् शिवात्मानं कपिश्रेष्ठं ब्रह्मविद्याविशारदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् लोकबन्धुं कृपासिन्धुं सर्वजन्तु प्ररक्षकं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् वीरपूजं महाबाहुं कमलाक्षं च धैर्यदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् हनुमन्त पंचकस्तोत्रं विधिवद्ध्या सदा पठेत्
लभते वाञ्छितं सर्वं विद्यां स्थैर्यं जनो ध्रुवम् रामायण सदानन्दं लङ्कादहनमीश्वरं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजम् अंजनाय सूनुमव्यक्तं रामदूतं सुरप्रियं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजं शिवात्मानं कपिश्रेष्ठं ब्रह्मविद्या विशारदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजं लोकबन्धुं कृपासिन्धुं सर्वजन्तु प्ररक्षकं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजं वीरपूजं महाबाहुं कमलाक्षं च धैर्यदं चिदात्मानं हनुमन्तं कलयाम्यानिलात्मजं हनुमन्तपञ्चकस्तोत्रं विधिवद्भ्या सदा पठेत् लभते वाञ्छितं सर्वं विद्यां स्थैर्यं जनो ध्रुवम्। ओम।